So let's begin this अरे रे रे, wait Aditi, what are you doing? Hey, why? What happened? How can you begin an event without taking the blessings of the God? Yeah, you're right. And what could be a better way to start our program with a dance that is divine and graceful? A dance that begins with prayer and speaks through its expressions. The divine classical dance of South. Bharatanatyam. Bharatanatyam is the oldest Indian classical dance form. It uses hand gestures, footwork, and expressions to tell stories. Today, these stories begin to the blessings of Lord Ganesha. So, put your hands together for our incredible Bharatanatyam team. Followed by Pata Pata Gali Pata by nursery students. विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धिताय नागाननाय श्रुतियज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते नमो नमस्ते नमो नमस्ते। मुदाकरात् मोदकं सदा विमुक्तिसाधकम् मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकम् नताशुभाशुनाशकं नमामि तं विनायकम् नमामि तं विनायकं नमामि तं विनायकं नमामि तं विनायकम् तकदिमितां तकझणुतां तकदिमि तकझणु तकदिमितां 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 तकतकिट तकिट दिमि तकझणुतां त्रिगतां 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 तकदिमिता त्रिगतां तेतरातिभीकरं नवोदितार्कभास्वरम् न मत्सुरारिनिर्जरं न ताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्
अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनम् पुरारि पूर्वनन्दनं सुरारि गर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कुन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिना हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योन्वहम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतां दोषतां सुसाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिराम्